विश्वकर्मा मनुस्त्वष्टस्तविष्टस्तविरो ध्रुवः अग्राह्यः शाश्वत कृष्णो लोहिताक्षप्रतद्धनः प्रभूतद्रिककुद्धामा पवित्रं मङ्गलं परम् ईशानप्राणदो प्राणो ज्येष्ठप्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमो धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरादर्शकृतघ्नकृतिरात्मवान् सुरेशः शरणं शर्मा विश्वरेता प्रजाभव अहः संवत्सरव्याळप्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिसर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिर्स्पृतः वसुर्वसुमना सत्या समात्मा संमितः समः अमोघपुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरः बभ्रो विश्वयोनिः